आदिभ्यो ब्रह्म संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यंकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। वेदो नित्यमधीयतां तदुदितं कर्मस्वनुष्ठीयतां तेने शस्य विधीयतामपचितिः काम्ये मतिस्त्यज्यतां पापौघः परिधूयतां भवसुखे दोषोऽनुसन्धीयताम् आत्मेच्छाव्यवसीयतां निजगृहात् तूर्णं विनिर्गम्यताम् आत्मेच्छाव्यवसीयतां निजगृहात् तूर्णं विनिर्गम्यताम्। वयं गतपर्याये पापौघः अर्थात पापानां यः समूहः अस्ति तस्य प्रक्षालनं करणीयमिति। स्वामीजी सर्वान् म्यूट् करोति वा? कस्यामपि मैक् आन् अस्ति, एकं क्रिक् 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 इति शब्दम् आगच्छति। तदा एकक्षणं कदाचित् व्यजनस्य शब्दः अस्ति, क्षणं तिष्ठतु, अहमेतत् सम्यक् करोमि। अस्तु अस्तु, धन्यवादः महोदय। इदानीं नास्ति? नास्ति, धन्यवादः। मस्तके एव एकं व्यजनं। ह्यः इत्युक्ते गतकक्षायां पापौघः परिधूयतां। पापौघः इत्युक्ते पापानां समूहः। विचारणीयः अंशः अस्ति पापानां समूहः इति कथनेन कः अभिप्रायः। तदा तस्मिन् विषये किञ्चित् टेक्निकली अस्माभिः ज्ञातव्यं भवति। पापं पुण्यम् इति द्विधा कर्मणां परिणामः भवति। वयं पूर्वम् एतस्मिन् विषये चर्चितवन्तः। अस्माकं यादृक् कर्माणि भवन्ति, यादृक् इत्युक्ते मनसा वाचा कर्मणा इति त्रिधा कर्माणि भवन्ति। परं वयं कर्मणा इत्युक्ते देहेन शरीरद्वारा इन्द्रियादिद्वारा यानि कर्माणि भवन्ति तेषां कर्मणाम् एव प्रायः विचारं कुर्मः। अन्येषां कर्मणां विषये अस्माकं सूक्ष्मदृष्टिः न गच्छति। अतः वयं प्रायः तस्मिन् विषये अवधानमपि न कुर्मः। कर्माणि शरीरद्वारा भवन्ति अथवा
बुद्धिद्वारा मनद्वारा भवन्ति, ज्ञानेन्द्रियद्वारा वा कर्मेन्द्रियद्वारा वा। वाचा इति वदामः चेत् कर्मेन्द्रियाणि, मनसा इति वदामः चेत् अंतरिन्द्रिय मनः बुद्धिः। अतः कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि, ज्ञानेन्द्रियाणि अपि कर्मेन्द्रियाणि आश्रित्य एव विषयान् स्वीकुर्वन्ति। अतः कर्मेन्द्रियाणि एव प्रमुखानि भवन्ति। एवं एतानि यानि कर्माणि सन्ति त्रिधा रञ्जितानि कर्माणि भवन्ति। मनसा रञ्जितं, बुद्ध्या रञ्जितम् इति एकं, कर्मेन्द्रियादि द्वारा रञ्जितम् इति एकं। रञ्जितम् इत्युक्ते अस्माकं सहभागः, तत्र तद्वारा कार्यं भवति, तस्मिन् संलग्नता, तस्य अर्थः रञ्जितमिति। अथवा शरीरद्वारा वा कर्माणि भवन्ति, परन्तु सर्वेषां प्रमुखमस्ति मनः। शरीरद्वारा कर्माणि भवन्ति चेत् बुद्धिरपि अस्ति, मनः अपि अस्ति। यदि शरीरद्वारा कर्माणि न सन्ति, उपविश्य वयं वदामः, भाषणं कुर्मः, चिन्तनं कुर्मः, किमपि कुर्मः, तदा अन्य द्विविध कर्माणि भवन्ति। अतः शरीरद्वारा कर्माणि चेत् मनः अपि अस्ति, बुद्धिरपि अस्ति। शरीरद्वारा कर्माणि न सन्ति, केवलं बुद्धिद्वारा कर्माणि सन्ति, मनद्वारा कर्माणि सन्ति, तदा इन्द्रियाणि अपि न भवन्ति। परन्तु इन्द्रियाणि अपि इन्द्रियाणां द्वारा कर्म अस्ति चेत् मनबुद्धि भवत्येव। एवं क्रमशः एवं कर्मणां प्रभावः भवति। अस्माकं यथा मानसिकी स्थितिः भवति तदनुसारम् अस्माकं कर्मणां प्रभावः भवति। यदि मनः पवित्रमस्ति, पवित्रभावनया कार्यं कुर्मः, तदा निश्चयेन पुण्यकार्यमेव भवति। यदि मनसि अपवित्रता अस्ति, द्वेषः अस्ति, मलमस्ति, मलः इत्युक्ते मनः रागरञ्जितम् इत्युक्ते यदि सत्वगुणरञ्जितं मनः अस्ति तर्हि पुण्यकार्ये प्रेरितं भवति। यदि रजोगुणः अस्ति अस्माकं मनसि अथवा तमोगुणः अस्ति तर्हि पापकार्याणां बाहुल्यं भवति। एवं पापं पुण्यम् इति द्विधा कर्माणि भवन्ति। यदा वयम् एतत् कुर्मः तदा कर्मणः त्रिधा व्यवस्था भवति। एकं वर्तमान समये यानि कर्माणि भवन्ति तानि कर्माणि उच्यन्ते क्रियमाणकर्माणि। क्रियमाणकर्माणि गच्छता कालेन इत्युक्ते यदा पास्ट भवति तदा अग्रे गत्वा तानि एव कर्माणि सञ्चितकर्माणि भवन्ति। सञ्चितम् इत्युक्ते यथा वित्तकोशे वयं धनसञ्चयं कुर्मः अथवा घटे कलशे किमपि सञ्चयं कुर्मः, धनं नाणकं स्थापयामः, तया रीत्या तानि कर्माणि सञ्चितकर्माणि भवन्ति। अनन्तरं भविष्यत्काले यानि कर्माणि अस्माकं द्वारा भवन्ति तानि आगामिनि कर्माणि भवन्ति। अतः कर्माणि त्रिधा सन्ति। एकं सञ्चितं पूर्वकृतं कर्म, डिपोजिट् इव स्थापितम्, एकत्र स्थापितमस्ति। द्वितीयमस्ति वर्तमानकाले जायमानानि कर्माणि, तानि सञ्चितकर्माणि भविष्यन्ति। तृतीयमस्ति भविष्यत्काले जायमानानि कर्माणि। एवं एतानि सर्वाणि अपि कर्माणि सर्वेषाम् अपि संग्रहः तत्र तेषां कर्मणां यः प्रभावः भवति, फलं भवति। यदि कर्म पुण्यात्मकमस्ति तर्हि सुखम् इति फलं, पापात्मकमस्ति तर्हि दुःखम् इति फलं गतपर्याये वयम् आलोचितवन्तः। इदानीं कर्माणि यदा दुःखरूपाणि सन्ति इति अवगच्छामः, इत्युक्ते दुःखम् अनुभूयते, तदा तस्य परिणामः अस्ति भूतकाले अस्माभिः
अयोग्य कर्माणि जातानि सन्ति, अतः तेषां द्वारा पापानां संग्रहः अस्ति। इदानीं पापौघः परिधूयतां तस्य अर्थः अस्ति संचित कर्माणि यानि सन्ति तेषां ज्वालनं करणीयमस्ति, समापनीयमस्ति। संचित कर्मणां ज्वालनं केवलं ब्रह्मज्ञान द्वारा, आत्मज्ञान द्वारा एव संभवति। अर्थात ज्ञानमेव तेषां कर्मणां ज्वालनं करोति। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते अर्जुन इति उक्तमस्ति। हे अर्जुन, ज्ञानाग्निः एव सर्वाणि कर्माणि ज्वालयति, भस्मसात् करोति। इदानीं पूर्वं मया उक्तम्, अस्माकं देहः शरीरम् इत्युक्ते तत् सम्पूर्णं जगत् प्रारब्धमस्ति, अस्माकं कर्मणां फलमस्ति। तदनुसारमेव गृहं, तदनुसारमेव देशः, तदनुसारमेव स्थानं, तदनुसारमेव परिवारः, तदनुसारमेव माता पिता सर्वेपि सम्बन्धिनः, सर्वेषामपि ऋणानुबन्धः अस्ति। अस्माकं गृहस्य पुरतः यदि एकः शुनकः अस्ति तर्हि सः अपि अस्माकं कर्मणां प्रभावेण अस्ति। अस्माकं गृहस्य अन्तः शुनकः अस्ति, सः अपि अस्माकं कर्मणां प्रभावेण अस्ति, ऋणानुबन्धः अस्ति। अस्माकं गृहस्य पुरतः एकः वृक्षः अस्ति, सः अपि कर्मणां प्रभावेण अस्ति। एवम् अस्माकम् एव कर्मणां प्रभावेण भवति। जगतः यदा रचना ब्रह्मणा कृता तदा जगति ये जीवाः सन्ति सर्वेषां चिन्तनं कार्यं सर्वं समानं नास्ति। समानं नास्ति, अतः फलमपि समानं भवितुं न अर्हति। अतः फलस्य व्यवस्था ईश्वरेण कृता। यः यादृशं कर्म करिष्यति सः तादृशं फलं प्राप्स्यति। अतः तदनुसारेण कर्मणां फलव्यवस्था संसारे अस्ति। चिन्तयतु, एकम् उदाहरणं वदामि। संसारे अस्माकं यादृशं कर्म अस्ति तादृशं फलम् ईश्वरः ददाति। यदि चिन्तयतु, अस्माकं कर्म किञ्चित् अद्भुतम् अस्ति, तस्य फलम् इत्युक्ते तदर्थं भोगार्थं पदार्थः यदि सृष्ट्यां नास्ति तर्हि उत्पन्नं भविष्यति। यतः सामान्यम् उदाहरणं वदामि, मनुष्यः अपि सदा सर्वदा स्वस्य आवश्यकतानुसारं सः अन्वेषणं करोति, गवेषणं करोति, संशोधनं करोति, निर्माणं करोति, उत्पादनं करोति। अतः चिन्तयतु, पूर्वकाले अग्निप्रज्वालनाय केवलं पाषाणखण्डाः आसन् अथवा काष्ठमासीत्। इदानीम् अग्निप्रज्वालनाय कतिविधव्यवस्था अस्ति। मनुष्यः स्वयमेव स्वस्य आवश्यकतानुसारं, तदर्थम् उच्यते आवश्यकता आविष्कारस्य जननी अस्ति। यथा आवश्यकता, अस्माकं गृहे यथा आवश्यकता भवति वयं तथा गृहस्य रचनां कुर्मः। अनुभवस्य आधारेण पश्यामः, गृहे व्यवस्था सम्यक् नास्ति, नूतनगृहस्य निर्माणसमये सर्वं तत् करेक्ट् कुर्मः अथवा भग्नं कृत्वा पुनः निर्माणं कुर्मः। एवं मनुष्यः यदा स्वयं एतत् सर्वं करोति तदा ब्रह्मा, यः प्रजापिता ब्रह्मा समग्रस्य जगतः सञ्चालनं करोति, सः चिन्तयति, अरे रे एतस्य कर्माणि किञ्चित् पृथक् सन्ति, परन्तु अस्माकं संसारे तद् सः पदार्थः एव नास्ति, अतः पदार्थस्य निर्माणं करोति। अतः जगति अस्माकं सर्वेषां कर्मणां प्रारब्धं यदस्ति तद्वारा एव, तदनुसारेण एव पदार्थानां रचना भवति। अत्र द्रष्टव्यं किमस्ति, मम एतत् कथितुं यः अभिप्रायः अस्ति, अस्माभिः अस्माकं यदि कार्येषु मनः सम्यक् भवति, शान्तं शुद्धं रागद्वेषरहितं यदि मनः भवति,
तर्हि तद् यत् कार्यं भवति तत् कार्यम् अर्थात् तत् कर्म अस्माकं कृते शुद्धं सात्विकं भावनाम् इत्युक्ते भावना सहितं तत् भवति, तदानयति तस्मिन् फले प्रारब्धे। अतः अस्माकं कर्मसु अस्माभिः शुद्धिः आनेतव्या भवति, करेक्शन् आवश्यकं भवति। एतावता कर्मणाम् उपरि भगवता भाष्यकारेण शंकराचार्येण भारः दत्तः। तदनन्तरं भवसुखे दोषोऽनुसन्धीयताम् इति यदा उक्तं तदा भवः संसारः अस्माकं कर्मणां फलमस्ति इति मया उक्तम्। अतः संसारे यत्किमपि सुखं दुःखम् अनुभूयते तद् अस्माकं कर्मणाम् आधारेण अस्ति इति इदानीम् अस्माभिः नोट् करणीयं, स्मरणीयम्। अतः तत्परिवर्तनाय अस्माभिः अस्माकं यानि कर्माणि सन्ति अर्थात् कर्मसु अस्माकं या मानसिकता अस्ति, अस्माकं या शैली अस्ति, तत्र परिवर्तनम् आवश्यकम् अस्ति। तत्र परिवर्तनं करणीयं चेत् अस्माभिः पुरतः विद्यमानं वस्तु अस्ति तद् द्रष्टव्यं, तत् पश्यामः चेत् शीघ्रं परिवर्तनं भवति। उदाहरणं यथा शतवारं वदति विषं न खादतु, विषखादनेन एवं भवति। अस्तु, परन्तु यदा विषं पुरतः आगच्छति तदा एव विषविषये तस्य ज्ञानं भवति, पुरतः इत्युक्ते अनुभवम्। अथवा द्वितीयम् उदाहरणं शतवारम् उच्यते, शास्त्राणि वदन्ति सुरापानं मद्यपानं न करणीयम्, अथवा तादृश पदार्थानां मादकद्रव्याणां सेवनं न करणीयं, ड्रग् सेवनेन किं भवति इति यावदपि वदामः सः किं करोति, कियत् शृणोति। परन्तु यदा स्वयं तस्मिन् पतितः भवति अनन्तरं बहिरागन्तुं मार्गं न प्राप्नोति तदा सः चिन्तयति अरे रे किम् एतत्, किं करोमि। अतः विद्यमानं पदार्थम् इदानीं तादृशम् एकं जनं पुरतः स्थापयित्वा ड्रग् कारणेन एतस्य एषा स्थितिः इति यदि अस्माकं परिचितं बालं वा कमपि वयं पश्यामः, पश्यतु का स्थितिः भवति, तदा सः तस्मिन् विषये सम्यक्तया चिन्तनं कर्तुं शक्नोति इति बहु सामान्यः विषयः अस्ति। अतः भगवान् शंकराचार्यः वदति भवसुखे अर्थात् संसारे यत्र वयं सुखम् अस्ति इति पश्यामः तेषु पदार्थेषु दोषदर्शनं करोतु। अतः पदार्थेषु दोषदर्शनकार्यम् अत्र करणीयमिति सूच्यते। अस्तु, भवसुखे दोषोऽनुसन्धीयताम् इति उक्तं, दोषाणाम् अनुसन्धानं करणीयम्। अनुसन्धानं करणीयं चेत् कथम्? अनुसन्धानं करणीयं चेत् तस्य पदार्थस्य विषये अस्माभिः चिन्तनीयं भवति। इदानीं यः पदार्थः अस्ति सः पदार्थः यदि दुःखरूपः तर्हि तस्य कृते तु वयं शीघ्रं त्यक्तुं विचारं कुर्मः। बहु सामान्यम् उदाहरणं वदामि। यदि कोऽपि चिन्तयतु, कोऽपि तादृशः जनः अस्ति यस्य मुखं द्रष्टुं न इच्छामः, पुरतः आगच्छति चेतेव अस्माकं मनसः शान्तिः गच्छति। अतः वयं जानीमः सः प्रतिदिनं 5 वादने एतेन मार्गेण गच्छति इति चिन्तयामः चेत् वयं 5 वादनात् पूर्वं गमिष्यामः अथवा 5 वादनानन्तरं गमिष्यामः। तस्य मुखं द्रष्टुं प्रयासं न कुर्मः, कारणं तस्मात् सुखं न लभ्यते। परन्तु यदि कस्यचित् तथा अस्ति, कश्चन तथा अस्ति यस्य मुखं दृष्ट्वा सुखम् अनुभूयते, तदा किंचित शीघ्रं गन्तव्यं चेतपि वयं प्रतीक्षां कुर्मः। बहिरागच्छेत् अनन्तरं गच्छामि, किमर्थं? मुखं द्रष्टव्यं।
कदाचित् तस्य आगमने विलम्बः अस्ति चेत् प्रतीक्षां कृत्वा स्थापयामः। एकं कार्यद्वयमपि अस्माकं नष्टं भविष्यति, चिन्ता नास्ति। किमर्थं? मुखं द्रष्टव्यम्। इदानीं मुखं द्रष्टुं वयं पञ्चकार्याणि त्यजामः, तद् योग्यं वा अयोग्यं वा? अस्माकं कार्याणि त्यजामः, अस्माकं वृथा समयं नाशयामः, वृथा कुर्मः। एतत् सर्वं सामान्यम् उदाहरणं वदामि, अवगन्तुं शक्यते। तात्पर्यं किम् अस्ति? यस्मिन् पदार्थे अस्माभिः सुखम् इति लक्ष्यते अथवा अनुभूयते इति अस्ति, सः पदार्थः अपि दुःखदायकः अस्ति, तस्मिन् विषये चिन्तनं करणीयम्। पदार्थः अस्ति, समस्या नास्ति। पदार्थः कदा पर्यन्तं भविष्यति? पदार्थः एतत् कोऽपि न नयेत्, चौर्यं न कुर्यात् इति एकं भयं भवति चेत् कष्टं। भग्नं न भवेत्, भग्नं भवति चेत् कष्टं। नष्टं न भवेत्, नष्टं भवति चेत् कष्टम्। अनन्तरं समाप्तं भवति, पुनः दुःखमेव भवति। अतः यस् पदार्थः यस्मिन् समये सुखं यच्छन् भवति, तस्मिन् समये दुःखमपि यच्छन् भवति। तस्मात् सिक्युरिटी भयं, तस्मात् अन्य भयं, तस्य अन्य भयं, बहुविध भयानि भवन्ति। अतः इति एकं। द्वितीयं किमस्ति? अस्माकं मनः ईश्वरकार्ये भवेत्, आत्मचिन्तने भवेत्। यस्मिन् मार्गे इदानीं गन्तुं प्रयासं कुर्मः, तस्मिन् मार्गे भवेत्। तत् त्यक्त्वा अन्यत्र चिन्तनं करोति, अतः तदपि अयोग्यमेव। एतदर्थं संसारे यत् सुखम् अस्माभिः दृश्यते, वस्तुतः तत् सुखमपि दुःखमेव अस्ति। एकं बहु उत्तमम् उदाहरणं वदामि। शास्त्रेषु वर्णनम् अस्ति, स्वर्गलोकः इत्युक्ते तत्र किमपि करणीयं नास्ति। अत्र तु एकं काफी प्राप्तव्यं चेदपि गत्वा गैस ऑन करणीयं, क्षीरम् आवश्यकं, क्षीरं नास्ति चेत् आपणात् आनेतव्यं, क्षीरं स्थापनीयं, तत्र स्थित्वा द्रष्टव्यं, न चेत् क्षीरं बहिरागच्छेत्, अधिकं क्वथितं भवति चेत् क्षीरं पतति तावदेव नास्ति, पतनानन्तरं कार्यं वर्धितं भवति, स्वच्छं करणीयं, पुनः न्यूनमपि भवति, अतः पुनः निर्माणं करणीयं, तद् पीत्वा पुनः प्रक्षालनमपि करणीयं, पात्रप्रक्षालनं करणीयं, कतिविधकार्याणि सन्ति। एकम् एतत् स्वर्गलोकं गच्छति चेत् किमपि न आवश्यकं, केवलं काफी इति वक्तुमपि आवश्यकता नास्ति। मनसि इच्छां करोतु, काफी आवश्यकमस्ति, काफी उपस्थितं भवति। एतादृशं लोकं कः न इच्छेत्? परन्तु तत् लोकं प्राप्तुम् एतस्मिन् लोके सम्पूर्णं जीवनम् अस्माभिः व्यायामः करणीयः। तदर्थं सूचितकर्माणि करणीयानि। प्रतिदिनं उपवासः करणीयः, यज्ञः, यागः, प्रातः उत्थाय स्नानं कृत्वा ब्रह्ममुहूर्ते 4 यज्ञस्य आरम्भः करणीयः, अग्निहोत्रकार्यं करणीयम्। एतद् व्रतं तद् व्रतं कृत्वा अपि पुनः स्वर्गलोकस्य प्राप्तिः तु एतेन शरीरेण न भवति। शरीरं त्यक्त्वा मरणं प्राप्य एव स्वर्गलोकः गन्तव्यः। स्वर्गलोकं गत्वापि किं भवति? यावत् कालपर्यन्तं धनमस्ति इत्युक्ते पुण्यमस्ति, तावत् कालपर्यन्तमेव तिष्ठति। अस्माकं गुरवः वदन्ति, इदानीं भवान् भारते अस्ति, इतः अमेरिकां वा जपान् वा कुत्रचित् गच्छति, भवान् एकं सम्यक् होटेल् स्वीकृत्य तिष्ठति। कदा पर्यन्तं होटेल् मध्ये स्थातुं शक्नोति? यावत् कालपर्यन्तं भवतः समीपे धनमस्ति, भवतः कार्ड् कार्यं करोति, क्रेडिट् कार्ड् अपि एकवारं समाप्तं भवति। तत् समाप्तं भवति चेत् होटेल् जनः किं करिष्यति? भवन्तं तत्र स्थापयिष्यति, क्षिपति। तथैव स्वर्गलोकः अपि अस्ति। यस्मिन् दिने पुण्यं समाप्तं तस्मिन् दिने एव पुनः ततः साक्षात् पतनमेव। केनापि आर्डर् दातव्यं नास्ति, भवान् इदानीं भवतः कार्यं समाप्तं कृपया गच्छतु, साक्षात् पतति मृत्युलोकं भूम्यामेव। अतः स्वर्गलोकतः अपि प्रत्यागमनम् आगत्य पुनः किं करणीयं? पुनः 1 2 3 अ इ ई करणीयम्, आरम्भतः कर्माणि। एवं पश्यामः चेत् किं सुखमस्ति?
आजीवनं दुःखम् अनुभूय गत्वा किंचित सुखम् अनुभूय आगत्य पुनः दुःखम्। अतः संसारे यत्र कुत्रापि पश्यामः वस्तुतः आत्मानं विहाय कुत्रापि सुखं नास्ति इति स्पष्टमस्ति। कर्मयोग भावनया अस्माकं मनः पवित्रं भवति, हृदयं पवित्रं भवति। मनः यदा पवित्रमस्ति, शान्तमस्ति, तदा अर्थात मनसः यांत्रिक स्थितिः नास्ति, तदा किमपि शास्त्रं यत् वदति अथवा अस्माकं ज्येष्ठाः वदन्ति चेत् तस्मिन् विषये सम्यक् श्रुत्वा विचारं कुर्मः चेत् बुद्धिः निर्णयं करोति। यदा बुद्धिः निर्णयं करोति चेत् तस्मिन् विषये वयं किमपि कर्तुं शक्नुमः। एतत् वयं गतसप्ताहे एतावत् चिन्तितवन्तः आस्म। इदानीं मानवहृदयस्य विचारणीयः आन्तरिकझञ्झावातः किमस्ति? सर्वेषां मनुष्याणां सुखम् अस्ति चेदपि दुःखमेव अधिकमस्ति। उदाहरणं यथा कोऽपि बहु सम्पत्तिवान् अस्ति, तथापि तस्य भयमस्ति, मम सम्पत्तिः नष्टा न भवेत्, मम सम्पत्तिः कोऽपि न अपहरेत्, सम्पत्तिं कोऽपि न अपहरेत्। यदि पुत्राः सम्बन्धिनः न सन्ति तर्हि सम्पत्तिः अस्ति परन्तु भोक्तुं जनाः न सन्ति, तस्य चिन्ता, रक्षणस्य चिन्ता। एवं बहुविधचिन्ताः वयं सामान्यतः पश्यामः। अत्र किञ्चित् सामान्यमेकम् उपलक्षणं किञ्चित् पायिण्ट् दत्तमस्ति। एकं तु प्रत्येकमपि जनः तस्य मृत्युभयं भवति। अहं मर्त्यः अस्मि, एकस्मिन् दिने मरणं प्राप्स्यामि, अतः यदा मृत्युभयं भवति तदा एकं भयं सर्वदा यदा तिष्ठति तदा अन्यत्र कुत्रापि सुखं तेन सम्यक्तया नानुभूयते। बहु स्पष्टमस्ति, बहु सुन्दरं गृहमस्ति, लॉक व्यवस्था अपि बहु सम्यक् अस्ति, परन्तु यदि जनाः लुण्ठकाः आगच्छन्ति इति भयमस्ति चेत् सम्यक् सुरक्षा अस्ति, गार्ड अस्ति, सर्वमस्ति, तथापि लुण्ठकाः अत्र सन्ति इति एकं भयं सम्यक् निद्रां प्राप्तुम् अवसरं न ददाति। बहु सामान्यमस्ति। अतः मृत्युभयं यदा अस्ति, किञ्चिदपि अनारोग्यम्, कोरोना एकवारं किञ्चित् आगतम्, अनन्तरं जनानां कथं भयम् इति चिन्तयामः, दृष्टवन्तः वयम् इति एकं। द्वितीयमस्ति, अहम् अल्पज्ञः अस्मि, अहम् अज्ञानी अस्मि, एतद् न जानामि, जानामि चेत् अहमपि, इदानीं बहवः धनिकाः सन्ति, सर्वे चिन्तयन्ति अहमपि एवं करोमि परन्तु कर्तुं न शक्नोमि। किमर्थं? मम सामर्थ्यं नास्ति, मम ज्ञानं नास्ति, मम समीपे सम्पत्तिः नास्ति, अहम् अल्पज्ञः अस्मि, अल्पशक्तिमान् अस्मि, अल्पधनवान् अस्मि इत्यादि इत्यादि। तस्मिन् विषये कस्य चिन्ता? मम समीपे एतद् नास्ति, एतत् प्राप्तव्यम्, अर्थात् अहम् अपूर्णः अस्मि, मया पूर्णेन भाव्यम्। येषां समीपे एकः पादः नास्ति, सः यः धावनं करोति तस्य पादौ एव पश्यति। ममापि पादः स्यात् चेत् अहमपि धावनं कर्तुं शक्नुयाम्। यस्य समीपे पादद्वयमस्ति सः किं करोति? यस्य समीपे एकम् इन्द्रियं नास्ति दुःखम् अनुभवति, यस्य समीपे सर्वाणि इन्द्रियाणि सन्ति सः किं करोति? दुःखं सर्वदा तिष्ठति। बहु एका उत्तम वार्ता अस्ति। एकः राजा आसीत्, सः तस्य राज्यं सम्यक् आसीत्, शत्रूणाम् आक्रमणमपि नासीत्, राज्ये सुखमासीत्, शान्तिः आसीत्, सर्वमपि आसीत्, तथापि सः बहु दुःखी आसीत्। तस्य दुःखं किम् इत्युक्ते सर्वं सम्यक् अस्ति परन्तु कोऽपि आक्रमणं करोति चेत्, सर्वं सम्यक् अस्ति, मम परिवारे एव कोऽपि दुष्टः भवति चेत्, दुष्टः नास्ति, शत्रुः नास्ति, तथापि भयं, तथा दुःखी आसीत्, बहु दुःखम्। अनन्तरं कश्चन एकः तस्य राज्यस्य विद्वान् यदा आगच्छति,
सः तस्य पुरतः वदति मम एषा स्थितिः अस्ति किं करणीयं सः चिन्तयित्वा वदति एतस्य केवलं मनसः रोगः अस्ति मानसिकरोगः अतः किं करणीयम् इति उपायं वदति सः वदति महाराज यदि कोऽपि तादृशः जनः ततः बहवः जनाः स्युः ये बहु सुखिनः स्युः कस्यचित् एकस्य सुखिनः एकं युतकं भवान् स्वीकरोतु युतकम् इत्युक्ते शर्ट् एकं शर्ट् तस्य स्वीकरोतु एकं परिधानं तस्य स्वीकरोतु परिधानं प्राप्नोति चेत् भवतः दुःखं गच्छति अनन्तरं राजा अनुक्षणं त्वरितं सर्वान् आदिष्टवान् गच्छतु अन्वेषणं करोतु बहवः सैनिकाः गतवन्तः यः कोऽपि सैनिकः यं जनं पश्यति एषः बहु हास्यं कुर्वन् अस्ति बहु सुखेन अस्ति ओ एषः सुखी स्यात् इति चिन्तयित्वा गत्वा यदा पृच्छति यद् भवतः जीवने यदि किञ्चित् अपि दुःखं नास्ति भवान् यदि सर्वदा सुखी अस्ति तर्हि भवतः युतकं ददातु मम राजा इष्टवान् अस्ति तदा सः वदति तत्सर्वं सत्यं परन्तु मम एकं दुःखम् अस्ति समग्रे राज्ये प्रजासु गणमान्याः सर्वेषाम् एकमेव उत्तरम् आसीत् गच्छता कालेन एकः कश्चन वस्त्रमपि नास्ति एवमेव उपविष्टः अस्ति यदा सूर्यस्य आतपः भवति दिक्परिवर्तनं करोति सुखेन उपविष्टः अस्ति कापि चिन्ता नास्ति तं दृष्ट्वा ते एषः निश्चयेन सुखी अस्ति इति पृष्टवन्तः सः उक्तवान् यदि भवतः जीवने किमपि दुःखं नास्ति भवान् सर्वदा सुखी इति अनुभूयते तदा मम राजा एवम् इच्छति वस्त्रं भवतः सः उक्तवान् भवान् कः इति सः उक्तवान् अहं सैनिकः अस्मि सः उक्तवान् अहं सैनिकैः सह वार्तालापं न करोमि भवतः वैयक्तिकम् अस्ति चेत् पृच्छतु यस्य समस्या अस्ति तं प्रेषयतु इदानीं गत्वा ते राजानं प्रार्थितवन्तः राजा अस्ति न आगच्छति सेनापतिं प्रेषितवान् पुनः सेनापति समीपं तदेव उक्तवान् गच्छतु अन्ततः गत्वा राजा आगतः यदा राजा आगतः अनन्तरं सः यदा प्रार्थितवान् तदा तस्मिन् समये अपि एकं तु दूरतः आसीत् आदेशं ददाति स्म इतोपि समीपम् आगतवान् सः न शृणोति एषः आगत्य अन्ततो गत्वा सः पादौ पतितवान् विनम्रतया यदा उक्तवान् तदा सः वदति पश्यतु सुखं दुःखं भवतः मनसि अस्ति मम समीपे एकमपि वस्त्रं नास्ति तथापि अहं सुखी अस्मि मम समीपे सायंकालस्य कृते भोजनस्य व्यवस्था नास्ति तथापि मम दुःखं नास्ति मम समीपे सेवकाः न सन्ति तथापि मम दुःखं किमपि नास्ति एतत् सर्वं भवान् पश्यन् अस्ति अतः भवान् भवतः मनः एकवारं रिक्तं करोतु मम समीपे युतकं नास्ति अहं भवते युतकं ददामि आहत्य आशयः कः अस्ति मनः एव तदर्थमेव उपनिषदि उच्यते अमृतबिन्दु उपनिषद अस्ति मन एव मनुष्याणां कारणं बन्धमोक्षयोः मन एव मनुष्याणां कारणं बन्धमोक्षयोः विषयेभ्यः मनः बद्धं भवति अनन्तरं निर्मुक्तं मनः एव यदा विषयाः न भवन्ति तदा निर्मुक्तं मनः एव मुक्तं भवति बन्धनरहितं भवति आहत्य तात्पर्यं किमस्ति अस्माभिः अस्माकं यत्किमपि भयमस्ति अहं मर्यादाबद्धः अस्मि तावत् कर्तुं न शक्नोमि अस्तु मम शरीरस्य एतदेव सामर्थ्यमस्ति गजस्य शरीरमस्ति शक्ति अधिका अस्ति मम शरीरमस्ति शक्ति अधिका नास्ति अतः एवं चिन्तनं किञ्चित् मनुष्याणां भवति तस्मात् कष्टं तस्मिन् विषये यदि सः पदार्थानां विषये चिन्तयति तेषां मर्यादाः इति चिन्तयति मम मर्यादापेक्षया पदार्थानां मर्यादा इति चिन्तयति चेत् तस्मिन् सः तदुभयं तदानीं न भवति अतः एकं द्वितीयं किमस्ति वयं जीवने वस्तुतः किम् इच्छामः सुखम् इच्छामः कीदृशं सुखम् इच्छामः अहम् इदानीं वदामि अहं सुखं ददामि एकमासपर्यन्तं सुखेन भवान् स्थास्यति अनन्तरं पुनः एकमासपर्यन्तम् अथवा 6 मासपर्यन्तं दुःखं भविष्यति
तदा कः स्वीकरोति? न, तादृशं सुखं न, नित्यसुखम् आवश्यकम्। नित्यसुखम् आवश्यकम्, परन्तु सुखं कुत्र प्राप्नोति? अनित्यपदार्थेषु। मम प्रतिदिनं बुभुक्षा भवति, तादृशम् अन्नं ददातु, एकवारं खादामि, अनन्तरं जीवने कदापि बुभुक्षा न भवेत्। तादृशम् अन्नं किं बासमती रैस् अस्ति अथवा बाबा रामदेवस्य गोधूमचूर्णमस्ति? अत्र बहु प्रसिद्धमस्ति। सः बाबाजी अस्ति, योगीपुरुषः अस्ति, साधकः अस्ति, अतः किञ्चित् योगपूर्णं भक्ष्यमिति, तथा नास्ति। यदि नित्यसुखम् इच्छति तर्हि अनित्यपदार्थद्वारा नित्यसुखं कदापि न प्राप्यते। निम्बवृक्षद्वारा आम्रफलं कदापि न प्राप्यते। आम्रवृक्षस्य निम्बवृक्षस्य संयोजनं करोति चेदपि स्वादपरिवर्तनं भविष्यति, परन्तु निम्बवृक्षतः आम्रफलमिति कदापि न शक्यम्। व्यवहारे यदि शक्यं नास्ति तर्हि अनित्यपदार्थद्वारा नित्यं सुखं कथं प्राप्तुं शक्यते? कथमपि शक्यं नास्ति। एतत् चिन्तनं यदि करोति तदा अवगच्छति यद् नित्यसुखं कुत्र अस्ति, तत् सः कः पदार्थः, तस्य अन्वेषणं कर्तुम् इच्छा भवति। सामान्यतः किमस्ति, किञ्चित् बहु सम्यक् गुणानि सन्ति, विषयः सम्यक् अस्ति, आवश्यकता अस्ति, अतः अहं वदन् अस्मि। पश्यतु, इन्द्रियाणि सन्ति, एतानि इन्द्रियाणि यथा बाल्यावस्थायाम् उदरस्य सामर्थ्यमस्ति, किमपि खादतु जीर्णं भविष्यति। अहं तु काष्ठं यदि खादामि तदपि जीर्णं भवति स्म। इदानीं सुपक्वम् अन्नमपि जीर्णं न भवति। किमर्थं? तद्वत् नेत्रसामर्थ्यं पूर्वं बहु दूरपर्यन्तं सूक्ष्म वस्तु अस्ति चेत् द्रष्टुं शक्यते स्म। सूच्यां सूत्रं प्रवेशनीयं चेत् माम् आह्वयन्ति स्म। इदानीम् अहम् उपनेत्रं विना अक्षराणि अपि द्रष्टुं न शक्नोमि। नेत्रस्य मर्यादा, नेत्रस्य मर्यादा अस्ति, अक्षराणि द्रष्टुं न शक्नोमि, परन्तु द्रष्टुम् इच्छायाः समाप्तिः नास्ति। सुगर् अस्ति, परन्तु खादितुम् इच्छायाः समाप्तिः नास्ति। खादितुं मर्यादा अस्ति। हस्तद्वारा इदानीं वस्तु उन्नयनं न शक्यते, तथापि वस्तु प्राप्तुम् इच्छा अस्ति। इन्द्रियाणि पूर्वं समर्थानि आसन्, परन्तु सामर्थ्यं गतम्। अतः किमुच्यते? विषयान् भुक्ताः भोगान् भुक्ताः वयमेव भुक्ताः। वस्तुतः वयं यत् सुखं प्राप्तुं यानि पदार्थानि ऐस्क्रीम् इत्यादिकं सर्वं खादितवन्तः, वस्तुतः वयम् ऐस्क्रीम् खादितवन्तः इति न, ऐस्क्रीम् एव अस्मान् खादितवन्तः। वयं रसगोलकं खादितवन्तः इति रसगोलकम् एव अस्मान् खादितवन्तः, रसगोलकानि एव अस्मान् खादितवन्तः। भोगाः न भुक्ताः वयमेव भुक्ताः इति स्पष्टतया द्रष्टव्यं, ज्ञातव्यं भवति। बहु उत्तमवार्ता अस्ति कठोपनिषदि। नचिकेता यमराज समीपं यदा गच्छति, दिनत्रयं द्वारे तिष्ठति, अनन्तरं परिवारजनाः, यमराजस्य पत्नी, मन्त्री सर्वे बहु चिन्तिताः भवन्ति। ब्राह्मणबालकः अस्ति, बहिः उपविष्टः अस्ति, अन्तः प्रवेष्टुं सः न इति वदति। यावत् कालपर्यन्तं यमः मम स्वामी न आगच्छति, कारणं मम पिता यमराजाय दत्तवान् अस्ति माम्, अतः यमः एकवारम् आगच्छतु, अनन्तरम् एव अहं तस्य आदेशानुसारमेव करिष्यामि, अहम् अत्रैव तस्य प्रतीक्षां करिष्यामि। 3 दिनानि अतीतानि, सः किमपि न खादन् अस्ति, जलमपि स्वीकुर्वन् नास्ति। अतिथिः वैश्वानरः भवति, अग्निः भवति। अतिथि सत्कारं न कुर्मः चेत् गृहस्य सुखं शान्तिः सर्वं नष्टं भवति। यमराजस्य पत्नी चिन्तिता। यमराजः आगतः, अनुक्षणं पत्नी आगत्य उक्तवती, भवान् अन्यत् किमपि न करोतु। पादरक्षां निष्कासितवान् अस्ति, अस्तु,
अग्रे इदानीं शीघ्रं जलं स्वीकरोतु, गच्छतु, ब्राह्मणद्वारे अस्ति, ब्राह्मणबाला अस्ति, पादप्रक्षालनं करोतु, तस्य आतिथ्यं करोतु। यमराजः गत्वा तस्य नचिकेतसः पादप्रक्षालनं कृत्वा पाद्यम् अर्घ्यं दत्त्वा अनन्तरं गृहं प्रति आनयति, उपवेशयति, आगमनस्य कारणं पृच्छति, सः वदति। अनन्तरं यमराजः वदति, प्रथमं तु 3 दिनानि भवान् मम गृहे एवमेव अनशनम् अन्नं विना स्थितवान्, अतः वरत्रयं भवान् स्वीकरोतु यदिच्छति। यमराजः प्रथमं वरं स्वीकरोति स्वकर्तव्यानुसारं पितुः सुखं, द्वितीयं वरं स्वीकरोति समाजहिताय, समाजकल्याणार्थं नाचिकेत विद्या अग्निविद्या येन स्वर्गलोकस्य प्राप्तिः भवति। तृतीयं वरं यदा स्वस्य कृते स्वीकरोति आत्मज्ञानं ददातु इति, तदा यमराजः तस्मिन् समये एव स्टक् भवति। एषः बालकः आत्मज्ञानविषये पृच्छन्नस्ति, अहम् एतस्मै आत्मज्ञानं ददामि चेत् बालः अस्ति, बालबुद्धिः अस्ति, एतस्य सामर्थ्यं किम्? आत्मज्ञानं सर्वेभ्यः दातुं न भवति। एषः बालबुद्ध्या पृच्छन्नस्ति अथवा एतस्य सामर्थ्यम् अस्ति, अतः यमराजः सम्यक् परीक्षणं करोति। परीक्षणं करोति इत्युक्ते वदति, भवान् तु बालः अस्ति, भवान् इदानीं विद्याम् इच्छति चेत् विद्यां ददामि, धनं ददामि, क्रीडनकं ददामि, वदतु, यदा आवश्यकं तद् वदतु, अहं सर्वं ददामि। नचिकेतसः मुखस्य उपरि किमपि प्रभावः नास्ति, परिवर्तनमेव नास्ति। अनन्तरं पुनः यमराजः चिन्तयति, तद् बहु सामान्यम् अस्ति, अतः एवं चिन्तयति। तदा यमराजः वदति, भवान् वदति चेत् अहं भवते आयुष्यं ददामि, भवते धनं ददामि, प्रभूतं धनं ददामि, सम्पत्ति ददामि, राज्यं ददामि, अनन्तरं बहुविधं सामर्थ्यं ददामि। सः किमपि न वदति। अन्ततो गत्वा सः एतद् ददामि तद् ददामि वदन्नेव भवति। पुनः वदति, पश्यतु, मृत्युलोके सर्वम् अस्ति चेदपि स्वर्गलोकस्य अप्सराः न सन्ति, स्वर्गलोकस्य गायिकाः न सन्ति, स्वर्गलोकस्य गायकाः न सन्ति। पश्यतु, अत्र मम अत्र सभायां स्वर्गलोकस्य अत्र मम लोकस्य अप्सराः सन्ति, अप्सरसः सन्ति, क्षम्यताम्, अप्सरसः सन्ति, अत्र गायकाः सन्ति, उत्तमाः सङ्गीतज्ञाः सन्ति, एतान् सर्वान् ददामि, भवान् नयतु, स्वस्य सेवां कारयतु। अनन्तरं यमराजः चिन्तयति, अस्तु, एतान् सर्वान् नयामि, परन्तु यदि इन्द्रियाणि न सन्ति भोगं कर्तुम्, अनन्तरं यदि सामर्थ्यं नास्ति, यदि आयुष्यं नास्ति, मरणं प्राप्नोति चेत् किम्? अतः आयुष्यमपि ददामि, भवान् यावदिच्छति जीवतु, यावदिच्छति भवान् भवतः इच्छानुसारम्, अर्थात् शतवर्षाणि न, भवान् सहस्रं वर्षाणि, लक्षवर्षाणि, युगं युगान्तरपर्यन्तं भवान् तिष्ठतु, भोगं करोतु, परन्तु आत्मविद्याविषये जिज्ञासां न करोतु। तदा बहुलोभं दत्वापि अन्ततो गत्वा नचिकेता कथं सुन्दरम् उत्तरं ददाति। मन्त्रः अस्ति कठोपनिषदः, शोभावामर्त्यस्य यदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वं जीवितमल्पमेव तवैव वाहास्तव नृत्यगीते। हे यमराज, हे गुरुदेव, आचार्य, सः इदानीं गुरुः अस्ति, आचार्य अस्ति, हे परमेश्वर, भवान् यत् किमपि वदन् अस्ति, हे अन्तकैतत्, हे अन्तक, एतत् यत् किमपि भवान् यच्छन् अस्ति, अन्तक इत्युक्ते यमराजः, एते सर्वे कीदृशाः सन्ति? शोभावा, अर्थात श्वः अभावः, अद्य जगतः सुख पदार्थाः सन्ति, श्वः न सन्ति, श्वः नष्टं भविष्यन्ति। तावदेव न, इन्द्रियाणाम्, एते सर्वेपि पदार्थाः इन्द्रियाणां तेजः जरयन्ति, एतेषां भोगेन इन्द्रियाणां तेजः नष्टः भवति। तावदेव न, अपि सर्वं जीवितम् अल्पमेव, एतत् सर्वमपि किमस्ति? जीवने सर्वम् अल्पमेव अस्ति, एतेन बहु किमपि सुखं नास्ति। एकमस्ति, द्वितीयम् आवश्यकं, द्वितीयमस्ति, तृतीयम् आवश्यकम्, अतः कदापि तेन सन्तृप्तिः नास्ति। हे यमराज, तवैव वाहास्तव नृत्यगीते,
एतद् यत् सर्वमस्ति नृत्यं गीतं वाहाः अर्थात् रथाः साधनानि भवान् यत्किमपि दातुम् इच्छति सर्वं भवानेव स्थापयतु मह्यं किमपि नावश्यकम् अर्थात् नचिकेतः सांसारिक पदार्थानां यत् क्षणिकत्वम् अस्ति कथं बहु सहजतया सूचयति द्रष्टव्यं तदेव अस्ति अस्माभिः अस्माकं पुरतः विद्यमानाः ये पदार्थाः सन्ति तेषां मर्यादा द्रष्टव्या बहु स्वाभाविकमस्ति मया पूर्वमुक्तं नित्यं फलम् अर्थात् सुखं यत् सुखं कदापि समाप्तं न भवति कदापि न्यूनं न भवति तादृशं सुखं पदार्थेषु नास्ति कृतेन कर्मणा नास्ति अर्थात कर्म द्वारा तादृशं सुखं प्राप्तुं न शक्यते यतः कर्म द्वारा चतुर्विधमेव प्राप्तुं शक्यते मया पूर्वम् उक्तमेव आसीत् उत्पाद्यम् आप्यं विकार्यं संस्कार्यं चतुर्णामपि मर्यादा अस्ति पंचमं विधमेव नास्ति अतः नित्यं सुखं यत् नोत्पद्यते नित्यं सुखं यदस्ति तद न उत्पद्य यदि उत्पद्यते तर्हि नित्यं नास्ति जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च किमपि यदि उत्पद्यते तर्हि नश्यते एव अतः उत्पद्यते चेत् विनाशः अवश्यं भावी अस्ति यतः वयं पूर्वमेव चतुर्विधं गतिः भवति कर्मणां कर्मफलस्य वस्तूनां पदार्थानाम् इति पूर्वं दृष्टमेव आसीत् अस्तु इतोपि किं चिन्तनीयम् अन्यत् चिन्तयितुं शक्यते विषयेषु वस्तुषु परिस्थितिषु इदं किं चिन्तनीयं कष्टसाध्यता किमपि कुर्मः कष्टमस्ति अर्थात् कष्टं विना एकमपि पदार्थं वयं प्राप्तुं न शक्नुमः कदाचित् किम् अस्ति पुत्रः अथवा पुत्रः वदति पितुः समीपं पिता आनीय ददाति पुत्रस्य कष्टं किमिति प्रश्नः भवितुमर्हति खलु पिता आनीय ददाति पितुः कष्टमस्ति पुत्रस्यापि कष्टमस्ति पुत्रः अपि बहुवारं चिन्तयति अहं वदामि पिता दास्यति वा न दास्यति अथवा एतत् कथं स्वीकरणीयं किमस्ति अतः कष्टं तु अस्ति परं पदार्थं प्राप्तुं बहु कष्टमस्ति तत् एकं तु पदार्थेषु विषयेषु सुखेषु कष्टसाध्यता द्वितीयमस्ति अनित्यता अर्थात् सः पदार्थः सर्वदा न तिष्ठति नष्टं भवत्येव अनित्यता तृतीयमस्ति परिच्छिन्नता पदार्थः यावदपि भवतु परन्तु तस्य लिमिटेशन् अस्ति यथा यावदिच्छामः तावत् नास्ति वयं गृहं निर्माणं कर्तुम् इच्छामः परन्तु गृहं बहु बृहत् कृत्वा अपि कियत् बृहत् कुर्मः व्हाइट हाउस अपि बहु बृहत् अस्ति चेत् कियत् बृहत् अस्ति तावत् बृहत् नास्ति ततोपि बृहत् इच्छामः एकं द्वितीयं दुःखरूपता यः पदार्थः सुखं ददाति सः श्वः यदि न भविष्यति तर्हि तस्य दुःखं भवत्येव यथा महाभारते धुन्धुकारी भवति एकः ब्राह्मणः पुत्रम् इष्टवान् ऋषयः उक्तवन्तः भवतः जीवने पुत्रसुखं नास्ति मास्तु न स्वीकरोतु न एकं पुत्रं ददातु एकं पुत्रं ददातु अनन्तरं फलं दत्तवान् तेन परिणामः कः अभवत् सः पुत्रः एव तस्य पितुः कृते कष्टकारकः अभवत् मारितवान् एव नाशितवान् परिवारम् अर्थात यत्र सुखं पश्यामः कदाचित् सर्वमपि सम्यक् अस्ति उत्तमः पुत्रः अस्ति बहु सुखं ददाति अथवा उत्तमं मित्रम् अस्ति बहु सुखं ददाति उत्तमः व्यवसायः अस्ति बहु सर्वं प्राप्यते परन्तु यदा नष्टं भवति यदा हानिः भवति तदा दुःखं ददाति एव अर्थात सर्वोऽपि पदार्थः दुःखरूपत्वं कदापि न त्यजति तदर्थमेव भगवद्गीतायां भगवान् वदति भवान् जगतः सुखविषये बहु प्रयासं न करोतु मम भक्तिं करोतु अनित्यमसुखं लोकम् इमं प्राप्य भजसु माम् इमं लोकम् अनित्यम् असुखम् अर्थात एतत् जगत्
नित्यं नास्ति लोकस्य सर्वे पदार्थाः सर्वदा न तिष्ठन्ति असुखम् एते सुखरूपं न सन्ति सुखरूपाणि न सन्ति एतानि तर्हि किं करणीयं मां प्राप्य भजस्व अर्थात भवान् मम भक्तिं करोतु एवं साधकेन अस्माभिः किं करणीयं भवति अन्ततो गत्वा उच्यते आत्मजिज्ञासा करणीया भवति अन्तिमः बिन्दुः आगच्छति आत्मजिज्ञासा अर्थात आत्मेच्छा व्यवसीयताम् वयं बिन्दुद्वयम् अग्रिमसप्ताहे कृत्वा एकं श्लोकं समापयितुं प्रयासं करिष्यामः इदानीं कोऽपि किमपि प्रष्टुमिच्छति चेत् प्रष्टुं शक्यते प्रश्नः अस्ति महोदय प्रश्न अनन्तरम् इच्छामि परन्तु तत्र भवान्